हरि ओम्। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवते तृतीयस्कन्धे अध त्रयस्त्रिंशत्तमोऽध्यायः। मैत्रेय उवाच। एवं निशम्य कपिलस्य वचो जनित्री सा कर्दमस्य दयिता किल देवहूतिः। विस्रस्तमोहपटला तमभिप्रणम्य तुष्टाव तत्त्वविषयाङ्गिदसिद्धिभूमिम्। देवहूतिरुवाच। अधाप्यजोन्दः सलिलेशयानं भूतेन्द्रियार्थात्ममयं वपुस्ते गुणप्रवाहं सदशेषबीजं यद्यौ स्वयं यज्जठराब्जजातः। स एव विश्वस्य भवान् विधत्ते गुणप्रवाहेण विभक्तवीर्यः। सर्गाद्यनीहो विदधाभिसन्धिरात्मेश्वरो तर्क्यसहस्रशक्तिः। सत्वं भृतो मे जठरेण नाथ कथं नु अस्योदरये ददासीद विश्वं युगान्ते वडपत्रये गः छेदे स्म माया शिशुरङ्घ्रिपानः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। त्वं देहतन्द्रः प्रशमाय पाप्मना निदेशभाजां च विभो विभूतये यथावतारास्तव सूकरादयस्तथायमप्यात्मपथोपलब्धये। यन्नामधेयश्रवणानुकीर्तनाद्यल्प्रह्वणाद्यल् स्मरणादपि क्वचित् स्वादोऽपि सद्यः सवनाय कल्पते कुतः पुनस्ते भगवन्नु दर्शनात्। अहो बदश्यपचोतो गरीयान् यज्जिह्वाग्रे वर्तते नाम तुभ्यं ते पुस्तपस्ते जुहुः सस्नुराज्या ब्रह्माणुचुर्नाम गृह्णन्ति ये ते। तं त्वामहं ब्रह्म परं पुमांसं प्रत्यक्षोदस्यात्मनि संविभाव्यं स्वतेजसा ध्वस्तगुणप्रवाहं वन्दे विष्णुं कपिलं वेदगर्भं वन्दे विष्णुं कपिलं वेदगर्भं वन्दे विष्णुं कपिलं वेदगर्भम्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। मैत्रेय उवाच। ईडिदो भगवानेवं कपिलाख्यः परः पुमान् वाचाभिक्लवयेत्याह मातरं मातृवत्सलः। कपिल उवाच। मार्गेणानेन मादस्ते सुसेव्येनोदितेन मे आस्तितेन परां काष्ठामचिरादवरोत्स्यसि। श्रद्धस्वैतन्मदं मह्यं जुष्टं यद्ब्रह्मवादिभिः येन मामभवं याय मृत्युमृच्छन्त्यतद्विदः। मैत्रेय उवाच। इति प्रदर्श्य भगवान् सतीं तामात्मनो गतिं स्वमात्रा ब्रह्मवादिन्या कपिलोऽनुमतो ययौ। सा चापि तनयोक्तेन योगादेशेन योगयुक् तस्मिन्नाश्रमाबीडे सरस्वत्या समाहिता। अभीक्ष्णावगाह कपिशान् जटिलान् कुटिलाळकान् आत्मानं चोग्रतपसा बिभ्रती चीर्णं कृशम्। प्रजापते कर्धमस्य
तपो योगविजृम्भितं स्वगार्हस्थ्यमनौपम्यं प्रार्थ्यं वैमानिकैरपि पयभ्येन निभाष्यया दान्दारुक्मपरिच्छदाः आसनानि च हैमानि सुस्पर्शास्तरणानि च स्वच्छस्फटिककुड्येषु महामारतकतेषु च रत्नप्रदीपाभान्दिललना रत्नसंयुताः ऋह्योद्यानं कुसुमितैरम्यं बह्वमरद्रुमैः कूजद्विहं गमिथुनं गायन्मत्थमधुव्रतम् यत्र प्रविष्टमात्मानं विबुधानुचरा जगुः वाप्यामुल्पलगन्धिन्यां कर्दमीनोपलालितं हित्वा तदीप्सिततममप्याख्याखण्डलयोषिदां किञ्चिच्चकारवदनं पुत्रविश्लेषणातुरा हित्वा तबीप्सिततममप्याखण्डलयोषितां किञ्चिच्चकारवदनं पुत्रविश्लेषणातुरा वनं व्रव्रजिते पत्यावपत्यविरहातुरा ज्ञाततत्त्वाप्यभून्नष्टे वत्से गौरिववत्सला तमेव ध्यायती देवमपत्यं कपिलं हरिं बभूवाचिरतो वत्स निःस्पृहा तादृशे गृहे ध्यायती भगवद्रूपं यदाह ध्यानगोचरं सुदः प्रसन्नवदनं समस्तव्यस्तचिन्तया भक्तिप्रवाहयोगेन वैराग्येण बलीयसा युक्तानुष्ठानजातेन ज्ञानेन ब्रह्महेतुना विशुद्धेन तदात्मानमात्मना विश्वदोमुखं सानुभूत्या तिरोभूतनमाया गुणविशेषणम् ब्रह्मण्यवस्थितमतिर्भगवत्यात्मसंशये निवृत्तजीवापातित्वात् क्षीणक्लेशाप्तनिवृत्तिः नित्यारूढसमाधित्वात् परावृत्तगुणभ्रमा न सस्मार तदात्मानं स्वप्ने दृष्टमिवोत्थितः तद्देहः परतः पोषोऽप्यकृशश्चाद्यः सम्भवात् बभौ मलैरवच्छन्नः स धूम इव पावकः स्वाङ्गं तपोयोगमयं मुक्तकेशं गदाम्बरं दैवगुप्तं न बुबुधे वासुदेवप्रविष्टधीः एवं सा कपिलोक्तेन मार्गेणाचिरतः परम् आत्मानं ब्रह्मनिर्वाणं भगवन्तमवापः तद्वीरासीत् पुण्यतमं क्षेत्रं त्रैलोक्यविश्रुतं नाम्ना सिद्धपदं यत्र सा संसिद्धिमुपेयुषी तस्यास्तद्योगविधुदमाप्त्यं मर्त्यमभूत्सरित् स्रोतसां प्रवरा सौम्य सिद्धिदा सिद्धसेविता कपिलोऽपि महायोगी भगवान् विदुराश्रमात् मातरं समनुज्ञाप्य प्रागुदीचीं दिशं ययौ सिद्धचारणगन्धर्वैर्मुनिभिश्चाप्सरो गणैः स्तूयमानः समुद्रेण दत्तार्हणनिकेतनः आस्ते योगं समास्ताय सांख्याचार्यैरभिष्टुतः त्रयाणामपि लोकानामुपशान्त्यै समाहितः एतन्निगदितं तात यत्पृष्टोऽहं तवानघ कपिलस्य च संवादो देवहूत्याश्च पावनः य इदमनुशिणोति योऽभिधत्ते कपिलमुनेर्मदमात्मयोगगुह्यं भगवति कृदधि सुपर्णकेदावुपलभते भगवत्पदारविन्दम् य इदमनुशिणोति योऽभिधत्ते कपिलमुनेर्मदमात्मयोगगुह्यं भगवति कृदधि सुपर्णकेदावुपलभते भगवत्पदारविन्दम् हरि ओं तत्सत् श्रीमद्भागवते महापुराणे
वैयासिक्याम् अष्टादशसाहस्र्यां पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेयोपाख्याने त्रयस्त्रिंशत्तमोऽध्यायः समाप्तोऽयं तृतीयस्कन्धः सर्वत्र गोविन्दनामसङ्कीर्तनम् गोविन्द गोविन्द